सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण नमस्तस्यै नमस्तस्यै चाखिलेषु या भूतेषु सततं तस्मै व्याप्तिदेव्यै नमो नमः। स्थितिरूपेण या कृष्णमेतद्व्याप्यजगतो। नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः। तथा सुरेन्द्रेण दिनेषु सेविता। करोतु सानं शुभहेतुरीश्वरी। शुभानि भद्राणि विहन्तु चापदः। या साम्प्रतं चोद्धतदैत्यतापितैः अस्माभिरीशा च शिवै नमस्यते। या च स्मृता तत्क्षणमेव हन्ति नः। सर्वापदो भक्तिविनम्रमूर्तिभिः।